ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुंलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 47 पाठः गतपाठः प्रवृत्तः। अस्मिन् 47 पाठे तत्र साम आकम् इति सूत्रान्तर्गतत्वेन उदाहरणद्वयं, नाम युष्मदसम्बद्धम् एकम् उदाहरणं युष्माकम्, अस्मत्सम्बद्धम् अस्माकम् इति रूपद्वयं तत्र अस्माभिः साधितम्। ततश्च सप्तमी विभक्तौ अपि रूपाणि अस्माभिः साधितानि। त्वयि मयि युवयोः आवयोः युष्मासु अस्मासु इत्यादीनि। तत्र युष्मासु इत्यत्र इणः परत्वात् नैव षत्वं षकारस्तु तत्र स्वाभाव्येन एव वर्तते, नाम युष्मद्शब्दे एव षकारः वर्तते, सत्यम्। अस्मासु इत्यत्र तु सकारः एव वर्तते, दन्त्यः। आम्, तर्हि इमानि रूपाणि अस्माभिः साधितानि। तदनन्तरं युष्मदस्मद्शब्दयोः तत्र समासे का व्यवस्था भवति, नाम यावन्ति कार्याणि अस्माभिः पठितानि एतावता एतत् शब्दद्वयम् आदाय किं तावन्ति सर्वाणि अपि कार्याणि अत्र प्रवर्तन्ते वा अथवा न। समासे यदा तत्रापि विशिष्य समासे यदा युष्मदस्मत्शब्दयोः गौणत्वं भवति तदा, नाम गौणत्वे सत्यपि अत्र पठितानि यानि कार्याणि तानि प्रवर्तन्ते वा इति कृत्वा अग्रिमः विचारः आरब्धः। वस्तुतः समासव्यवस्था अपि तत्र प्रयुक्तप्रयोगानुसारम् एव भवतु, नाम समासे शिष्टैः ये प्रयोगाः कृताः वर्तन्ते तदनुगुणम् एव तत्रापि रूपाणि लब्धानि भवेयुः। तस्य बीजारोपणं तु त्वमावेकवचने युवावौ द्विवचने इत्यादि इति सूत्रपठनसमये तत्र द्विवचने एकवचने इत्यनयोः द्वयोः पदयोः द्विवचनप्रत्ययः अथवा एकवचनप्रत्ययः यः भवति तस्मिन् परतः इति एतादृशम् अर्थम् अनुक्त्वा युष्मदस्मत्शब्दौ यदा तत्र द्वित्वविशिष्टार्थवाचकौ भवतः एकवचनशब्दश्च इत्यनेन च युष्मदस्मत्शब्दौ यदा एकत्वविशिष्टार्थवाचकौ यदा भवतः तदा तत्र युव आदेशः, अव आदेशः अथवा त्व आदेशः अथवा म आदेशः भवति इति एतादृशसूत्रार्थकरणेन एव तत्र समासस्यापि व्यवस्थायाः बीजारोपणम् अथवा आरम्भः पूर्वमेव ग्रन्थकृता तादृशरूपेण सूत्रार्थं विधाय कृतः वर्तते। तस्य च फलं, नाम तद्रीत्या तत्र द्विवचने इत्यस्य अथवा एकवचने इत्यस्य च अर्थकरणस्य फलं
अग्रिमश्लोकचतुष्टयेन उच्यमानं वर्तते इत्यपि अस्माभिः श्रुतं। तत्र प्रथमः श्लोकः अस्माभिः पठितः। समस्यमाने द्व्येकत्ववाचिनि युष्मदस्मदी समासार्थः अन्यसंख्यश्चेत् स्तः युवावौ त्वमावपि इति एवं रीत्या अस्माभिः तत्र नाम प्रथमः श्लोकः पठितः। अस्य श्लोकस्य अर्थः अपि दृष्टः। यदि समस्यमाने युष्मदस्मदी द्व्येकत्ववाचिनी तदा समासार्थः अन्यसंख्यः चेदपि, नाम समासस्य अर्थः भिन्नसंख्यः अस्ति चेदपि युवावौ त्वमौ अपि स्तः चेदपि युवावौ त्वमौ अपि स्तः इत्यन्वयः। नाम तत्र व्याख्यायाम् अन्वयपूर्वकं सूत्रार्थः दृष्टः। ततः तत्र नाम त्वां मां वा अतिक्रान्तौ अतिक्रान्ताः इति, युवाम् आवां वा अतिक्रान्तौ अतिक्रान्ताः इति च विग्रहे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति समासन् लभमाने युष्मदस्मदी द्वित्वैकत्व अन्यतरविशिष्टार्थवाचिनी यदा तदा समासार्थः मुख्यविशेषभूतः अन्यसंख्यः चेदपि युष्मदस्मदर्थगतसंख्यापेक्षया अन्यसंख्याकः चेदपि युष्मदस्मदर्थगतद्वित्वे युवावौ तदर्थगत एकत्वे त्वमौ च द्विवचनैकवचनप्रत्ययपरत्वाभावे अपि भवतः। युवावादेशविधौ द्विवचनस्य त्वमादेशविधौ एकवचनशब्दस्य च यौगिकत्वाश्रयणात् इति तत्र पठितम्। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिषु अग्रे अस्माभिः तत्र श्रुतम्। एकवचने प्रत्यये परतः तु अमादेशौ, द्विवचने प्रत्यये परतः युवावादेशौ इत्यर्थाश्रयणे तु त्वां मां वा अतिक्रान्तौ अतिक्रान्ताः इति विग्रहे अतियुष्मत् शब्दे अत्यस्मत् शब्दे च युष्मदस्मदोः द्विवचने बहुवचने च प्रत्यये परे त्वमौ न स्यात्। एवं खलु। एतावतः तत्र भागस्य अस्माभिः पठनं कृतं। मूले उक्तस्य श्लोकस्य च तत्र अर्थः एवं विस्तरेण अस्माभिः ज्ञातः। तत्र एका पङ्क्तिः इतोपि अवशिष्यते। एतत् श्लोकसम्बन्धिनी या पङ्क्तिः वर्तते तस्याः विषये अपि पठित्वा वयम् अग्रिमश्लोकं प्रवेक्ष्यामः। अयञ्च अस्माकं क्रमे 47 पाठः प्रकरणस्यास्य। तन्नाम अस्माकं हलन्तपुल्लिङ्गप्रकरणस्य प्रवृत्तः। अधुना तावत् 48 पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र कथयति तथा युवाम् आवां वा अतिक्रान्तः। एकवचनप्रत्ययत्वं बहुवचन द्वारा युवावौ द्विवचनेन द्विवचनसंज्ञकः प्रत्ययः इति उच्यते। त्वमाव एकवचने इत्यत्र एकवचनेन एकवचनसंज्ञकः
संज्ञकः प्रत्यय एव उच्यते यदि तर्हि तत्र एका समस्या तु उक्ता। एवं खलु, नाम तत्र युष्मदस्मदोः द्विवचने बहुवचने च प्रत्यये परे त्वमौ न स्याताम्। एवं खलु, युवावौ अपि न स्याताम् द्विवचने प्रत्यये परे इति यदि तत्र अर्थः उक्तः। अग्रे तथा युवाम् आवां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः इति विग्रहे युष्मदस्मदोः एकवचने बहुवचने च प्रत्यये परे युवावौ न स्याताम्। युवावयोः विषये अधुना उच्यमानं वर्तते। आदौ त्वमावेकवचने इति न स्यात्, परन्तु वचनभेदेन उच्यमानं वर्तते। युवां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः इति विग्रहे युष्मदस्मदोः एकवचने बहुवचने च। यतोहि युवावौ द्विवचने इत्यनेन तु तत्र द्विवचनप्रत्यये परतः एव युवावौ इति एतौ आदेशौ भवतः इति उच्यते। कदा? यदि तत्र द्विवचने इत्यस्य द्विवचनसंज्ञके प्रत्यये परतः इति अर्थं स्वीकुर्मः। एवं खलु, तदा युवावौ एव न स्याताम् इति अव्याप्तिः नैव स्याताम् इति सत्यम्, अव्याप्तिः स्यात् इत्यर्थः। एवं खलु, अपेक्षिते लक्षणे लक्ष्यस्य प्रवृत्त्यभावः, अप्रवर्तनम्, अव्याप्तिः, स च दोषः। दोषः कः? अन्ततः लक्ष्यसिद्धिः न भवति इत्येव खलु दोषः। एवं किल। अतः अयमत्र कश्चन विशेषः। एतदर्थमेव अत्र विशिष्टार्थः एकवचनं द्विवचनम् इत्यस्य दृष्टम्। तर्हि तदेव अत्रैव जिज्ञासा स्यात् अस्माकं, भोः उदाहरणानि कानि, कीदृशानि च तानि भवन्ति। एवं खलु इति चेत् अस्माभिः अचिरेण पठिष्यन्ते। श्लोकचतुष्टयं समाप्य मूले पश्यन्तु, तत्र त्वां मां वा अतिक्रान्तः इति विग्रहे अतित्वम् अत्यहं प्रथमपुरुषस्य एकवचने, अतित्वाम् अतिमां द्विवचने, अतियूयम् अतिवयं बहुवचने, तदनन्तरं द्वितीया अतित्वाम् अतिमाम् अतित्वां, द्वितीया द्विवचने अपि पश्यन्तु, अतित्वाम् अतिमाम् अतित्वान् अतिमान् अतित्वय अतिमय इत्यादीनि रूपाणि अस्माभिः पठिष्यन्ते। क्रमशः एकमेकं श्लोकम् आदाय पुनः श्लोकस्य अर्थं पुरस्कृत्य तेषामपि रूपाणि अस्माभिः वक्ष्यन्ते। सद्यः एतावत् विवरणं यद् अस्माभिः अत्र श्रुतं तद्विवरणं बुद्धौ संस्थाप्य इदं तत्र अस्माभिः बुद्धौ स्थापनीयं यद् युवावौ द्विवचने, नाम आहत्य इतोपि सरलतया यदि कथयामि, युवावौ द्विवचने त्वमावेकवचने एतत् कार्यद्वयं समासे अपि द्विवचनसंज्ञके प्रत्यये परतः अथवा एकवचनसंज्ञके प्रत्यये परतः एव प्रवर्तते इति नास्ति, परन्तु सर्वत्रापि प्रवर्तते। एकवचनं वा भवतु समासार्थस्य, द्विवचनं वा भवतु समासार्थस्य, बहुवचनं वा भवतु समासार्थस्य। समासार्थस्य नाम समस्तपदस्य। एवं खलु। एवमेव तत्र नाम उत्तमपुरुषे अपि उत्तम नैव
युवां नाम अस्मत् शब्दविषये अपि युष्मत् शब्दविषये अपि एवमेव अवगन्तव्यम् इति भावः। समीचीनम्। इदानीं वयं सद्यः द्वितीयं श्लोकं प्रति गच्छामः। अयं विषयः युवावौ द्विवचने त्वमावेकवचने इत्येतयोः विषये तत्र उक्तः वर्तते। सम्यक्। मया किं वक्तव्यमासीत्, त्वमावेकवचने इति यदस्ति तदपि नाम एकवचनसंज्ञके प्रत्यये परतः भवति इति नास्ति। समासार्थः तत्र एकवचनसम्बद्धः भवतु, द्विवचनसम्बद्धः भवतु, बहुवचनसम्बद्धो वा भवतु, तत्र अपि त्वमावु इति आदेशौ भविष्यतः। कुतः? प्रकृते एकत्वविशिष्टार्थवाचकत्वं युष्मदस्मदशब्दयोः स्वीक्रियते इति अर्थकारणात्। यदि तु एकवचनप्रत्ययः परतः भवति इत्येव अर्थः स्वीक्रियेत, तर्हि तु सः दोषः एव। नाम समासेषु अपेक्षितस्थलेषु द्वित्वे बहुत्वे चापि तत्र त्वमावेकवचने इत्यस्य प्रवृत्तिः न स्यात्। सम्यक्। अग्रिमं श्लोकम् अधुना वयं पश्यामः। अग्रे श्लोकः वर्तते। सुजस्ङेङस्सु परतः आदेशाः स्युः सदैव ते त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममाविति। इदमपि अनुष्टुप्वृत्ते एव पद्यं लिखितं वर्तते। सुजस्ङेङस्सु परतः एतावता एकः पादः भवति। आदेशाः स्युः सदैव ते इति द्वितीयः पादः भवति। त्वाहौ यूयवयौ तुभ्यम् इति तृतीयः पादः भवति। मह्यौ तव ममाविति इति चतुर्थः च पादः भवति। तत्र सुजस्ङेषु इति प्रथमं पदं भवति सप्तम्यन्तं, परतः इति तसि प्रत्ययान्तम् अव्ययं भवति। तद्धितप्रकरणे अस्माभिः पठितं वर्तते इदम्। आदेशाः इति आदेशशब्दस्य बहुवचनान्तं भवति। स्युः इति अस्भुः इति धातोः विधिलिङ्गि प्रथमाविभक्तेः प्रथमपुरुषस्य बहुवचनान्तं रूपं भवति। सदा एव इति एतद्वयम् अव्ययं भवति। ते इति तच्छब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं भवति। त्वाहौ त्वश्च अहश्च इति द्विवचनान्तं भवति। यूयवयौ यूयश्च वयश्च इत्यपि बहुवचनान्तं भवति। तुभ्यमह्यौ इत्यपि द्विवचनान्तं भवति। तव ममौ इत्यपि द्विवचनान्तं भवति। तस्मिन् सूत्रे अस्माभिः इमानि पदानि पठितानि। यूयवयौ जसि त्वाहौ सौ तुभ्यमह्यौ ङै तव ममौ ङसि। सुजस्ङेषु अत्र सुप्रत्ययः जस् प्रत्ययः ङे प्रत्ययः ङस् प्रत्ययः च विवक्षितः वर्तते। तेषाम् इतरेतरयोगद्वन्द्वः अत्र वर्तते। सम्यक्। अस्तु। तर्हि तत्र कथयति व्याख्यातारं पश्यामः। ननु युष्मदस्मदोः द्व्यर्थकत्वे युवावौ एकर्थकत्वे तु त्वमौ इति किं सार्वत्रिकम्? एवं खलु। युष्मदस्मदोः द्व्यर्थकत्वे युवावौ द्व्यर्थकत्वं यदा तयोः भवति तदा मपर्यन्तस्य युवावौ इत्येतौ आदेशौ भवतः। एकार्थकत्वे तु त्वमौ त्वमावेकवचने युवावौ द्विवचने इत्यनयोः विषये उच्यमानं वर्तते।
एकार्थकत्वे तु त्वमु इति किं सार्वत्रिकं नाम किं सर्वत्रापि भवति? नेत्याह तथा न भवति। एवं खलु नाम युष्मदस्मदोः द्व्यर्थकत्वे युवावौ एकार्थकत्वे च त्वमौ इति एवं रीत्या सूत्रार्थम् आश्रित्य अस्माभिः यः सिद्धान्तः प्रथमे श्लोके श्रुतः सः सिद्धान्तः किं सार्वत्रिकः वर्तते वा? यतोहि अस्माभिः तत्र समासार्थः भिन्नवचनः अस्ति यदि तर्हि अपि युवावौ त्वमौ च भवतः इत्युक्तम्। तर्हि सोऽयं सिद्धान्तः यः प्रथमकारिकया उक्तः अथवा प्रथमकारिकायां प्रतिपादितः सः किं सार्वत्रिकः? सार्वत्रिकः नाम तत्र सर्वासु विभक्तिषु सर्वेषु च वचनेषु प्रवर्तते वा? समासे समासार्थे सति एवं खलु इति जिज्ञासायां तत्र उच्यते न तथा नास्ति। यद्यपि तत्र श्लोके न इति पदनिवेशः नास्ति तथापि तद् तस्य अर्थं विज्ञाय स्पष्टीभवति यत् न गतश्लोके या व्यवस्था तत्र उक्ता युवावौ द्विवचने अपि च त्वमावेकवचने सा एषा व्यवस्था सार्वत्रिकी तु नास्ति। कुतः नास्ति तद् अग्रिमश्लोकं पठित्वा ज्ञास्यते। कथयति सुजस्ङेस्सु इति कथयति द्वितीये श्लोके अस्मिन् उत्तरार्धे त्वाहौ इत्यादि तत्तत् सूत्रप्रतीकग्रहणम्। अस्य श्लोकस्य यत् उत्तरार्धं वर्तते अर्थात् त्वाहौ यूयवयौ तुभ्यमह्यौ त्वमा तव ममौ ते ये तत्र परिगणिताः तौ नाम त्वाहौ इत्यादयः तत्र ये परिगणिताः वर्तन्ते ते अथवा त्वाहौ इत्यादीनि यानि पदानि उत्तरार्धे नाम श्लोकस्य उत्तरार्धे यानि दृश्यमानानि सन्ति तानि त्वाहौ इत्यादि नाम तानि तत्तत् सूत्रप्रतीकग्रहणपराणि भवन्ति। नाम तस्य सूत्रस्य प्रतिनिधित्वेन अत्र उपस्थितानि अथवा पठितानि वर्तन्ते इत्यर्थः। कथयति इति इत्यनन्तरं ये इत्यध्याहार्यम्। एवं खलु नाम इति यद्वर्तते तस्मात् परं वयं तत्र ये इत्यस्य अध्याहारं कृत्वा श्लोकस्य पूर्णतया अन्वयम् अर्थं वा अवगन्तुं शक्ष्यामः। क्व अन्ते अस्ति खलु इति। अतः सुजस्ङेङस्सु परतः आदेशाः स्युः सदैव ते के त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममौ इति ये एवं तत्र ये इति पठित्वा श्लोकस्य अन्वयः कर्तुं शक्यः। अन्वयपूर्वकमपि अर्थमग्रे कथयति पश्यन्तु व्याख्यातारं त्वाहौ स्वौ यूयवयौ जसि तुभ्यमह्यौ ङै इति सुजस्ङेङस्सु ये आदेशाः विहिताः ते अतियुष्मद् अत्यस्मच्छब्दाभ्याम् एकदविबह्वर्थवृत्तित्वेऽपि स्युः इति। एवं खलु त्वाहौ सौ तत्र सुप्रत्ययः परतः अस्ति। सुप्रत्ययः एकवचने भवति। यूयवयौ जसि अत्र जस् प्रत्ययः परतः भवति साक्षात् परिगणितः वर्तते। एवं खलु
बहुवचनस्य एव विषयः भवति तर्हि तु एषः प्रथमा विभक्तेः बहुवचने एव प्रवर्तते। तुभ्य मह्यौ ङै ङे प्रत्यये परतः एव प्रवर्तते। एवं खलु त्वाहौसौ तव ममौ ङसि इत्यपि वक्तव्यं खलु, तत् त्यक्तवान् व्याख्याता। तव ममौ ङसि तच्च ङस् इति प्रत्यये परतः एव भवति मानवः। कथयति इति सुजस् ङेङसु ये आदेशाः विहिताः ते युष्मदस्मत्शब्दाभ्याम् एकत्वबह्वर्थवृत्तित्वेऽपि स्युः। अत्र विभक्तिनिमित्तकत्वं सर्वत्रापि नाम क्वचित् एकत्वमेव दृश्यते, क्वचित् बहुत्वमेव दृश्यते। एवं खलु। यतोहि सु पश्यन्तु, सुजस् ङेङस्सु सु इत्यस्य सम्बन्धः वर्तते त्वाहौसौ इत्यनेन। श्लोकं यदि पश्यामः, जस् इत्यस्य सम्बन्धः वर्तते यूयवयौजसि इत्यनेन। ङे इत्यस्य सम्बन्धः वर्तते तुभ्यमह्यौ ङै इत्यनेन। ङस् इत्यस्य च सम्बन्धः वर्तते तत्र तव ममौ ङसि। एवं खलु। तर्हि किं कथयति नाम अत्र तु विशेषेण विभक्तयः परिगणिताः वर्तन्ते, नाम यासु विभक्तिषु परतः एव त्वाहादयः भवन्ति मानव। तर्हि अत्र उच्यते नाम ये आदेशाः विहिताः ते युष्मदस्मत् नाम अतियुष्मत् अस्मत् शब्दाभ्याम् एकद्विबहुवर्थवृत्तित्वेऽपि स्युः। एवं खलु। यथा उदाहरणाय जस् इति वर्तते, सः जसि एव इति न, एकत्वे वा द्वित्वे अपि भवितुम् अर्हति। एवमेव त्वाहौसौ इत्यत्र सु इति वर्तते। एवं खलु। सः सुप्रत्यये परतः एव न औ अपि च जसि परतः अपि भवितुम् अर्हति। एवं खलु। एवमेव ङे प्रत्यये परतः तुभ्यमह्यौ ङै इत्युक्तं खलु। ङै परतः एव भवेत्, एकवचनसंज्ञके प्रत्यये परतः एव भवेत् इति नास्ति। द्वित्वे वा बहुवर्थत्वे अपि भवितुम् अर्हति। एवं खलु। ततः युवावौ नैव तुभ्यमह्यौ ङै यूयवयौजसि तुभ्यमह्यौ ङै। तव ममावेकवचने तव ममावेकवचने त्वमावेकवचने खलु। तव ममौ ङसि, क्षन्तव्यः, तव ममौ ङसि, ङसि परतः भवति न अन्यत्रापि भवितुम् अर्हति इति अर्थः वर्तते श्लोकस्य। सुजस् ङेङस्सु परतः आदेशाः स्युः सदैव ते त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममाविति ये इति। तर्हि व्याख्यात्रा यः अर्थः उक्तः सः स्पष्टः किल। पुनः एकवारं पठामः। त्वाहौ यूयवयौ तुभ्यमह्यौ ङै इति ङेङसु ये आदेशाः विहिताः ते युष्मदस्मदशब्दाभ्याम् एकद्विबह्वर्थवृत्तित्वे अपि स्युः इत्युच्यते। कथयति ननु तत्रापि द्व्यर्थकत्वे युवावौ एकार्थकत्वे त्वमौ कुतः न इत्यतः आह। नाम तत्रापि नाम एताः ये विभक्तयः परिगणिताः अथवा एते विधयः ये परिगणिताः, नाम सु प्रत्ययः, जस् प्रत्ययः, ङे प्रत्ययः, ङस् प्रत्ययः च यदा परतः भवति तदा खलु एते विहिताः विधयः परिगणिताः के। त्वाहौसौ यूयवयौजसि तुभ्यमह्यौ ङै तव ममावेकवचने तव ममौ ङसि।
तत्र उच्यमानं वर्तते न तत्रापि द्व्यर्थकत्वे युवावौ एकार्थकत्वे त्वमौ कुतः न भवति इत्यतः एते इति मूले उक्तम्। इदानीं तृतीयश्लोकः अत्र आरब्धः भवति तद्विषये अपि पठनीयं वर्तते नाम याः विभक्तयः परिगणिताः उपरि श्लोके तत्र ते एव आदेशाः भविष्यन्ति ये तत्तद्विभक्तिसम्बद्धाः आदेशाः अस्माभिः एतावता पूर्वं पठिताः वर्तन्ते इति भावः। सम्यक् तदेव कथ्यते एते इति मूले पश्यन्तु। नाम आसु विभक्तिषु परतः अपि युवावौ द्विवचने त्वमावेकवचने इति यत् प्रथमे श्लोके उक्तं तद् आसु विभक्तिषु परासु अपि कुतः न प्रवर्तते? अथवा नाम द्व्यर्थकत्वे युवावौ एकार्थकत्वे त्वमौ कुतः न भवेत् अथवा भवेयुः इति कथयति। एते इति व्याख्याता कथयति तृतीयश्लोके पूर्वार्धम् एकं वाक्यं पश्यन्तु श्लोकमेव पठामः आदौ। एते परत्वात् बाधन्ते युवावौ विषये स्वके त्वमावपि प्रबाधन्ते पूर्वविप्रतिषेधतः इति। एवं खलु अनुष्टुपि निबद्धः अयमपि श्लोकः। एते परत्वात् बाधन्ते इति एकः पादः, युवावौ विषये स्वके इति द्वितीयः पादः, त्वमावपि प्रबाधन्ते इति तृतीयः पादः, पूर्वविप्रतिषेधतः इति च चतुर्थः पादः तत्र भवति। समीचीनं। ततः तत्र कथयति व्याख्याता तृतीयश्लोके पूर्वार्धम् एकं वाक्यं भवति तच्च पठितमेव अस्माभिः। तत् कथयति अग्रे नाम अन्वयमुखेन कथयति एते त्वाहादयः नाम त्वाहादयः के ये द्वितीये श्लोके परिगणिताः द्वितीये श्लोके अपि उत्तरार्धे ये परिगणिताः के त्वाहादयः एते त्वाहादयः स्वके स्वीये विषये अत्र अन्वयमुखेन श्लोकस्य व्याख्यां कुर्वन् अस्ति। स्वके अर्थात् स्वीये विषये सुजसादौ अर्थात् तत्रैव सुजस् इत्यादयः ये प्रथमे पादे परिगणिताः सूजस् ङेङस्सु युवावौ बाधन्ते युवादेशम् आवादेशं च प्रबाध्य प्रवर्तन्ते। एवं खलु कुतः इति चेत् परत्वात् अष्टाध्याय्यां यदि वयं पश्यामः तर्हि तत्र अस्माभिः पठितानि एव तानि सूत्राणि। तर्हि युवावौ द्विवचने त्वमावेकवचने इति सूत्रद्वयं पूर्वं भवति, परन्तु त्वाहौसौ यूयवयौजसि तुभ्यमह्यौ ङै तव ममौ ङसि इमानि च सूत्राणि परतः भवन्ति। अतः त्वाहादयः एते त्वाहौसौ इत्यादयः यद्यद्विभक्तिनिमित्तकाः वर्तन्ते तत्र स्वीये विषये नाम सुजसादौ तदेव युवावौ बाधन्ते नाम युवावौ प्रबाध्य प्रवर्तन्ते। कुतः परत्वात् इति उक्तमेव युवावापेक्षया एतेषां परत्वादित्यर्थः।
नाम युवावापेक्षया इत्येव न वक्तव्यं, युवावादयः ये वर्तन्ते, एवं खलु। तर्हि सत्यं, नैव युवावौ द्विवचने अपि च त्वमावेकवचने इति एते ये वर्तन्ते, एतेषाम् अपेक्षया एतेषां केषां त्वाहौसौ नाम त्वाहादीनां परत्वादित्यर्थः, एते परतः भवन्ति, अतः परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति वयं जानीमः। अतः परत्वात् एतेषां तत्र प्रवृत्तिः भवति इति भावः, एवं खलु। अपि च एतेषामपि नाम तत्तद्विभक्तौ परतः एव प्रवृत्तिः इति न इति उक्तमेव खलु पूर्वं। सूजस् ङेङसु इत्यस्य व्याख्यानसन्दर्भे तदपि बुद्धौ स्थापनीयं। तत्र उक्तं स्वाहौसौ त्वाहौसौ यूयवयोजसि तुभ्यमयो ङै इति सूजस् ङेङसु ये आदेशाः विहिताः ते अतियुष्मद् अत्यस्मत् शब्दाभ्याम् एकद्वि बहुवर्थवृत्तित्वे अपि स्युः इति। अतः तस्य फलम् अनुपदमेव अग्रे स्पष्टीभविष्यति यदा वयम् उदाहरणानि साधयिष्यामः। अतित्वम्, अत्यहम्, अतित्वाम्, अतिमाम् इत्यादीनि। अस्तु, परन्तु सिद्धान्तः अत्र सूक्ष्मतया ज्ञातव्यः। नाम समासे तत्र युष्मत् शब्दः अस्मत् शब्दः च यः वर्तते तस्य शब्दस्य का व्यवस्था, एकं तु तदेव तत्र द्विवचने एकवचने इत्यनयोः प्रत्ययार्थम् अस्वीकृत्य द्वित्वैकत्वविशिष्टवाचकत्वं युष्मदस्मदोः स्वीक्रियते इति कश्चन अर्थः तत्र गृह्यते। यदा तादृशद्वित्वैकवचनत्ववाचकत्वं न भवति तदा तत्र बहुवचने वा अथवा भिन्नसमासार्थे वा, एवं खलु, समासार्थस्य भिन्नवचने सति वा तेषां प्रवृत्तिः भवितुमर्हति इति। अस्तु, आं तर्हि किमुक्तं, युवावापेक्षया एतेषां परत्वादित्यर्थः। अग्रे गच्छति, ननु अस्त्वेवं त्वाहादिभिः युवावयोः बाधः, एवं खलु। नाम एवं सति ननु अस्त्वेवं एवं प्रकारेण त्वाहौ इत्यादिभिः युवावयोः बोधः। त्वाहौ इत्यादयः के? त्वाहौ, यूयवयौ, तुभ्यमह्यौ, तव ममौ, त्वाहौसौ, यूयवयौ जसि, तुभ्यमह्यौ ङै, तव ममौ ङसि। अस्त्वेवं त्वाहादिभिः युवावयोः बाधः कथयति, त्वमौ तु तेभ्यः परौ, एवं खलु। वयम् अष्टाध्यायीक्रमं यदि पश्यामः तर्हि त्वमावेकवचने इति तु परतः वर्तते। एतावता या चर्चा कृता सा चर्चा युवावौ द्विवचने इत्येतस्य विषये एव कृता। सत्यं सत्यम्। अतः एव युवावापेक्षया एतेषां परत्वात् इत्येव उक्तं तत्र, एवं खलु। यतः अष्टाध्यायीक्रमं यदि वयं पश्यामः, युवावौ द्विवचने यूयवयौ जसि, त्वाहौसौ, तुभ्यमह्यौ ङै, तव ममौ ङसि, तदनन्तरं वर्तते किं? त्वमावेकवचने। अतः युवावौ नाम युवावौ यौ आदेशौ स्तः तयोः बाधः तु यूयवयौ जसि, त्वाहौसौ, तुभ्यमह्यौ ङै, तव ममौ ङसि इति सूत्रचतुष्टयेन अङ्गीकुर्मः, परत्वात् भवति। परन्तु
एतद्विधिचतुष्टयं त्वमावेकवचने इत्यस्य बाधं कथं कुर्यात्? यतः त्वमावेकवचनं तु एतद्विधिचतुष्टयात् परतः वर्तते, तद्विषये उच्यमानम् अस्ति अत्र। कथयति, त्वमौ तु तेभ्यः परौ कथं तैः बाध्येतां, त्वमौ अर्थात् त्वमावेकवचने इति इत्यतः आह नाम अतः कथयति, किं कथयति, त्वमावपीति पूर्वेति उत्तरार्धम् एतं पठामः तृतीयस्य श्लोकस्य। किं कथयति, त्वमावपि प्रबाधन्ते पूर्वविप्रतिषेधतः इति। पूर्वविप्रतिषेधश्च अस्माकं कृते नूतनः नास्ति, तद्विषये असकृत् वयं श्रुतवन्तः स्मः। अतः किमुच्यते नाम त्वमावेकवचने इति परतः अस्ति चेदपि, नाम अत्र अभिप्रायः त्वमावेकवचने इति परतः अस्ति चेदपि तत्र पूर्वविप्रतिषेधेन एतत् सूत्रचतुष्टयद्वारा प्रबाध्यन्ते। तदेव कथयति, विप्रतिषेधे पूर्वं, विप्रतिषेधे सति पूर्वं पूर्वविप्रतिषेधः, एवं खलु। नाम तत्र पूर्वविप्रतिषेधतः इत्यत्र पूर्वविप्रतिषेधः इत्यत्र विग्रहं समासं च कथयन्नस्ति। विप्रतिषेधे सति पूर्वं पूर्वविप्रतिषेधः, एवं खलु। विप्रतिषेधः तुल्यबलविरोधः, तस्मिन् सति यत् पूर्वं सः पूर्वविप्रतिषेधः, नाम एतादृशे अर्थे, कस्मिन् अर्थे, विप्रतिषेधे सति पूर्वं पूर्वविप्रतिषेधः इत्युच्यते इति अत्र सुप्सुपा इत्यनेन समासः वक्तव्यः। अव्ययीभावादीनां चतुर्णां समासानाम् अत्र प्रवृत्तिः न भवति, अत एव केवलसमासः एषः वक्तव्यः इति भावः। ततः विप्रतिषेध इति शब्दः यदा सिद्धः भवति ततः तृतीयान्तात् तसिः, विप्रतिषेध तस्, सस्य ऋत्विसर्गे सति विप्रतिषेध तत्र विप्रतिषेधतः इति, नाम कोऽर्थः, विप्रतिषेधेन इति वस्तुतः अर्थः वर्तते तत्र। तत् कुतः, तद् नाम सार्वविभक्तिकस्तसिः अस्माभिः पठितः खलु तद्धितेषु, अतः अत्र तृतीयान्तात् तसिः प्रत्ययः अस्ति इति अवगन्तव्यम् अर्थानुरोधेन। सम्यक् कथयति, विप्रतिषेधसूत्रे परशब्दस्य इष्टवाचितया क्वचित् विप्रतिषेधे पूर्वकार्यस्य प्रवृत्त्याश्रयणात् इति भावः। अयमपि विषयः अस्माभिः प्रथमतया श्रूयमाणः नास्ति, अस्मिन् विषये पूर्वं वयं पठितवन्तः स्मः। परशब्दः तत्र इष्टवाचकः भवति, अतः लक्ष्यानुरोधेन विप्रतिषेधे सति परशास्त्रस्य बलवत्वं भवति, लक्ष्यानुरोधेन एव विप्रतिषेधे सति पूर्वशास्त्रस्यापि तत्र बलवत्वं भवति, एवं खलु। कथयति, प्रत्ययोत्तरपदयोश्च इति सूत्रभाष्ये तु, अस्तु, अस्याः पङ्क्तेः आरम्भात् पूर्वं तर्हि एतावता अस्माभिः किं ज्ञातम् इति चेत्, तत्र त्वमावेकवचने इति सूत्रं परतः वर्तते यदि अपि तत्र पूर्वविप्रतिषेधं पुरस्कृत्य पूर्वं विद्यमानैः चतुर्भिः विधिभिः त्वाहौसौ इत्यादिभिः तत्र
त्वमावेकवचने इत्यस्यापि बाधो भवति इति। सम्यक् अग्रे कथयन् अस्ति किं पश्यन्तु। प्रत्ययोत्तरपदयोश्च इति सूत्रभाष्ये तु त्वमावेकवचने इति सूत्रे शेषः इत्यनुवर्त्य, त्वमावेकवचने इत्यत्र शेषः इत्यस्य अनुवृत्तिः स्वीकृता। सूजस् ङेङस् भिन्नविभक्तिषु तत्र एषा युक्तिः स्वीकृता वर्तते। एवं खलु किमुक्तम्? अन्वत्रशेषः कः परिगणितः तदेव प्राक्तनसूत्रचतुष्टयेन यदुक्तं। सूजस् ङेङस् भिन्नविभक्तिषु इति व्याख्यातम्। एवं खलु कथयति तदेवं त्वमावेकवचने युवावौ द्विवचने इत्यत्र एकवचनद्विवचनशब्दयोः यौगिकत्वाश्रयणात् अव्याप्तिपरिहारार्थम् उक्त्वा अव्याप्तिपरिहारार्थत्वम् उक्त्वा अतिव्याप्तिपरिहारार्थत्वम् आह। एवं खलु तत्र अव्याप्तिः क्व जायमाना आसीत्? केषां? त्वमावेकवचने युवावौ द्विवचने इति आदेशानां। नाम यत्र द्विवचनविरुद्धप्रत्ययः एकवचनविरुद्धप्रत्ययश्च परतः भवति, अतः अत्र प्रत्ययार्थमेव न स्वीकुर्मः भोः। अत्र तु द्विवचने इत्यस्य एकवचने इत्यस्य वा प्रत्ययार्थमेव स्वीकुर्मः। प्रत्ययार्थे स्वीकृते प्रकृते क्षन्तव्यः, प्रत्ययार्थः न, परन्तु द्वित्वैकत्ववाचकत्वं स्वीकुर्मः। तत्र च समासार्थे तत्तत्प्रयोगसामर्थ्यात् यदा तस्य समासस्य एकत्व नाम एकार्थत्वं वा द्वित्वं वा बहुर्थत्वं वा भवति, तत्रापि तस्य प्रवृत्तिः भवतु इति एतादृशं व्याख्यानं तत्र आश्रीयते। एवं खलु अतः तद् प्रयोगवशादेव साध्यते। मुख्यः विषयः स एव अत्र चर्च्यमानः अस्ति। अस्तु, इदानीं क्वचित् अतिव्याप्तिरपि अस्ति। नाम अव्याप्तिपरिहारार्थत्वं तु उक्तम्, उपायः उक्तः, परन्तु इदानीम् अतिव्याप्तिः अपि वर्तते। नाम एवं रीत्या अव्याप्तेः परिहारः यः उक्तः सः परिहारः क्वचित् अनपेक्षितस्थलेषु अपि तत्र उक्तां व्यवस्थाम् उत्पादयन् वर्तते। अतः तस्य निवृत्तिः अतिव्याप्तिदोषपरिहारस्य उपायाः इदानीम् अग्रे कथयिष्यन्ते। नाम या एतावता व्यवस्था उक्ता सा व्यवस्था अनपेक्षितस्थलेषु अपि प्राप्यमाणा वर्तते। अतः ततः अपि तस्याः निवारणं कर्तव्यं वर्तते। सम्यक् किं द्व्येकसङ्ख्य इति चतुर्थः श्लोकः अस्मिन् सिद्धान्ते अन्तिमश्च अत्र वर्तते। पश्यन्तु, द्व्येकसङ्ख्यः समासार्थः बह्वर्थे युष्मदस्मदी तयोः अद्व्येकतार्थत्वात् न युवावौ त्वमौ च न इति। अस्य श्लोकस्य अधुना अर्थः अवगन्तव्यः। कथयति चतुर्थश्लोके अस्मिन् यदा तदा इति अध्याहार्यम्। एवं खलु नाम यदा क्व अध्याहार्यं, क्व योजयित्वा स्थापनीयं, तदा इति च क्व योजयित्वा स्थापनीयम् इति व्याख्याता कथयिष्यति। सामान्यतया पदपरिचयः तु अस्ति एव द्व्येकसङ्ख्यः
सम्यक्। प्रथमान्तं पदं भवति, बहुव्रीहि च समासः अत्र भवति। समासार्थः अत्रापि पदमिदं प्रथमान्तं भवति, तत्पुरुषः अत्र भवति। बफ्वर्थः, बफ्वर्थे इति सप्तम्यन्तं भवति। युष्मदस्मदी इति प्रथमाद्विवचनान्तं भवति। बफ्वर्थे युष्मदस्मदी इति प्रायः बफ्वर्थे युष्मदस्मदी इत्यस्य विशेषणं, तर्हि तु नपुंसकलिङ्गत्वेव तत्र ग्राह्यं, बहुव्रीहौ एव च। तयोः षष्ठ्यन्तं पदं भवति। द्वेकार्थत्वात् पञ्चम्यन्तं भवति। न अव्ययं, युवावौ प्रथमान्तं, त्वमौ प्रथमान्तं च न इति एतद्वयं च अव्ययम्। तत्र कथयति अग्रे, यदा युष्मान्, नाम अन्वयमुखेन व्याख्याता अर्थं कथयन् अस्ति। यदा युष्मान् अस्मान् वा अतिक्रान्तौ, अतिक्रान्तः, सम्यक्, इति विग्रहे समासे सति, पश्यन्तु, युष्मान् इत्यत्र बहुवचनम् अस्ति, अस्मान् इत्यत्र बहुवचनम् अस्ति, एवं खलु। अनयोः द्वयोः अपि अन्तर्भावः न तु युवावौ द्विवचने इत्यत्र भवति, न च त्वमावेकवचने इत्यत्र भवति, एवं खलु। कुतः? यतोहि बहुवचनत्वविषयः वर्तते। यदि तत्र वयं प्रत्ययार्थमेव स्वीकुर्मः द्विवचने इत्यनेन, एकवचने इत्यनेन च, तर्हि तु सर्वथा न भवति अन्तर्भावः, एवं खलु। तदेव कथयति, यदा युष्मान् अस्मान् वा अतिक्रान्तौ, अतिक्रान्तः इति विग्रहे समासे सति, पूर्वं तु सर्वत्र त्वं त्वां वा, युवाम् आवां वा, अतिक्रान्तः अतिक्रान्तौ अतिक्रान्तः, एवमेव अस्माभिः विग्रहः कृतः। परन्तु इदं बहुवचने इदानीम् उच्यमानं वर्तते। युष्मान् अस्मान् वा अतिक्रान्तौ अतिक्रान्तः, एवं खलु। कथयति, इति विग्रहे सति द्वित्वैकत्वविशिष्टः समासार्थः, समासार्थः कीदृशः भवति? द्वित्वविशिष्टः, एकत्वविशिष्टश्च, विवक्षितः अत्र भवति। कथयति, समासार्थः समासस्य मुख्यविशेष्यभूतः, नाम समासस्य मुख्यविशेष्यत्वेन यदा उच्यते। कथयति, युष्मदस्मदी तु बह्वर्थके, समासे विग्रहवेलायां पश्यन्तु, यदा युष्मान् अस्मान्, किं वचनं तत्र दृश्यते? बहुवचनम्, अर्थात् बह्वर्थकत्वेन तत्र युष्मदस्मदी प्रयुक्ते वर्तेते। कथयति, तदा युवावौ त्वमौ च न स्तः, तदा युवावौ द्विवचने इति न भविष्यति, त्वमौ इत्यपि च न भविष्यति। मानव कथयति, तयोः युष्मदस्मदोः, मूले श्लोकमपि पश्यन्तः गच्छन्तु, तत्र तयोः इत्युक्तं तृतीयपादे। तयोः नाम कयोः? युष्मदस्मदोः। द्वित्वैकत्वविशिष्टार्थकत्वाभावात्, नाम द्वित्वैकत्वविशिष्टार्थकत्वं तत्र नास्ति, यतोहि बहुवचनं प्रयुक्तं युष्मान् इति। कथयति, युवावौ युवावविधौ तु, युवावविधौ त्वमविधौ च, अर्थात् युवावौ द्विवचने, त्वमौ त्वमावेकवचने। कथयति, युष्मदस्मदोः द्वित्वैकत्वविशिष्टवाचित्वे सत्येव प्रवृत्तेराश्रयणात्, एवं खलु। युवावविधौ त्वमविधौ च, त्वां नाम त्वमावेकवचने,
एवं खलु। त्वमविधौ च, तर्हि त्वामाविधौ इति कथं कथयन्नस्ति? सूत्रं तु तत्र त्वमावेकवचने इत्येव खलु वर्तते। 17 सूत्रम्, अष्टाध्याय्याम्। एकस्य उक्तौ युष्मदस्मदोहमपर्यन्तस्य त्वमौ स्तः। हा, सम्यक् सम्यक्। त्वमौ एकवचने, त्वामावेकवचने इति नास्ति खलु, त्वमावेकवचने अस्ति। सम्यक् सम्यक्, अहमेव भ्रान्तः। कथयति युवावविधौ त्वमविधौ च युष्मदस्मदोः द्वित्व एकत्वविशिष्टवाचित्वे सत्येव। युष्मदस्मदोः द्वित्व एकत्वविशिष्टवाचित्वे सत्येव प्रवृत्तेः आश्रयणात्, तयोः प्रवृत्तिः भवति इति। एवं खलु। कथयति द्विवचने एकवचने च प्रत्यये परतः इत्यर्थाश्रयणे तत्र अतिव्याप्तिः स्यात् इत्यर्थः। नाम द्विवचने एकवचने इति नाम इति प्रत्यये परतः एवं रीत्या अर्थाश्रयणं यदि क्रियेत तर्हि तु अतिव्याप्तिः स्यात्, परं तादृशः अर्थः तत्र न क्रियते। वा न वा? अयमेव सन्दर्भः वर्तते यः अतीव अवधानेन चिन्तनीयः वर्तते। एवं खलु। यत्र युष्मच्छब्दः अस्मच्छब्दश्च द्वित्वविशिष्टवाचकः वर्तते, एकत्वविशिष्टवाचकः च वर्तते विग्रहवेलायां, तत्र समासार्थः एकत्वं भजेत, द्वित्वं भजेत, अथवा बहुत्वं वा भजेत। तत्र युवावौ द्विवचने त्वमावेकवचने इत्यनयोः प्रवृत्तिः भवति। परन्तु तत्र द्वित्वार्थविशिष्टवाचकः युष्मत् शब्दः अपि च युष्मदस्मदशब्दौ एकत्वार्थविशिष्टवाचकौ च युष्मदस्मदशब्दौ अपेक्षितौ भवेतां विग्रहवेलायां। समासार्थः तु कस्मिन्नपि अर्थे भवेत्। यदि तु तद् बहुवचने अस्ति, बहुत्वविशिष्टवाचकत्वं युष्मदस्मदशब्दयोः सूत्रेणोक्तं वर्तते इति अवधानं कुर्वन्तु। एवं खलु। तर्हि यदा बहुत्वविशिष्टवाचकत्वेन युष्मान् अतिक्रान्तः अतिक्रान्तः अस्मान् अतिक्रान्तः एवं रीत्या, अथवा अतिक्रान्तौ अतिक्रान्तः एवं रीत्या यदा विग्रहे अगौणावस्थायां युष्मदस्मदशब्दौ यदा तत्र तन्नाम बहुत्वेन प्रयुक्तौ तदा तु तत्र युवावौ द्विवचने त्वमावेकवचने इति न भवति। एवं खलु। तदेव उक्तमत्र। पश्यन्तु पुनः यदि पठन्ति इतोपि स्पष्टः विषयः भवति। यदा युष्मान् अस्मान् वा अतिक्रान्तो अतिक्रान्तः इति विग्रहे समासे सति द्वित्वैकविशिष्टः समासार्थः, द्वित्वैकत्वविशिष्टः समासार्थः समासस्य मुख्यविशेष्यभूतः युष्मदस्मदी तु बह्वर्थके, तदा युवावौ त्वमावौ च न स्तः, तयोः युष्मदस्मदोः द्वित्वैकत्वविशिष्टार्थवाचकत्वाभावात्। एवं खलु। कथयति युवावविधौ त्वमविधौ च युष्मदस्मदोः द्वित्वैकविशिष्टत्वा किमुक्तं युष्मदस्मदोः द्वित्वैकत्वविशिष्टवाचित्वे सत्येव प्रवृत्तेः आश्रयणात्। सम्यक्। इतः अग्रे
पठितम् एतावन्तं विषयं संस्मृत्य अग्रिमं विषयम् अपि पठिष्यामः। चतुर्थस्य श्लोकस्य इतोपि अर्थस्पष्टतां कुर्मः, ततः परम् उदाहरणेषु प्रवेक्ष्यामः। सम्यक्। एतावता अद्यतनपाठः उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 48 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।